श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। శ్రీగురుభ్యో నమః. శివానందలహరి ఇప్పుడు మనం నేర్చుకుందాం. కళాభ్యాం చూడాలంకృత శశికళాభ్యాం నిజతపః ఫలాభ్యాం భక్తేషు ప్రకటిత ఫలాభ్యాం భవతు మే శివాభ్యామస్తోక త్రిభువన శివాభ్యాం హృది పునర్భవాభ్యామానందస్ఫురదనుభవాభ్యాం నతిరియం गणन्ति शम्भोत्पच्चरितसरितः किल्बिषरजो तडन्ति धीकुल्या सरणिषु पतन्ति विजयतां दिशन्ति संसारभ्रमणपरितापोपशमनं वसन्ति मच्छेतो हृदभुवि शिवानन्दलहरी त्रयीवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोदारं चलदुरगहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे सहस्रं वर्तन्ते जगति विबुधाः क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलं हरिब्रह्मादीनामपि निकटभाजामसुलभं चिरं याचे शम्भोत्सिव तव पदाम्भोजभजनम् स्मृतौ शास्त्रे वैद्ये शकुनकविता गानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्व चतुरः कथं राज्ञं प्रीतिर्भवति मयि कोऽहं पशुपते पशूमां सर्वज्ञप्रथितकृपया पालय विभो घटो वा मृत्पिण्डो वाप्यणुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनं वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भोर्भज परमसौख्यं व्रजसुधीः मनस्ते पादाब्जे निवसतु वचस्तोत्रफणितौ करो चाभ्यर्चायां श्रुतिरपि कथा कर्णनविधौ तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे परग्रन्थान् कैर्वा परमशिव जाने परमतः यथा बुद्धिः सुप्तौ रजतमिति काचाश्मणिमणिः जले पैष्टे क्षीरं भवति मृगतृष्णासु सलिलं तथा देवभ्रान्त्या भजति भवधन्यं जडजनो महादेवे सं त्वां मनसि च नमत्वा क्षीरं भवति मृगतृष्णासु सलिलं तथा देवभ्रान्त्या भजति भवधन्यं जडजनो महादेवे सं त्वां मनसि च नमत्वा पशुपते गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्धं जडमतिः समर्प्यैकं चेतः सरसिजमुमानाथ भवते सुखेनावस्थातुं जन इह न जानाति किमहो नरत्वं देवत्वं नगवनमृगत्वं मशकता पशुत्वं कीटत्वं भवतु विहगत्वातिजननं सदा त्वत्पादाब्जस्मरण परमानन्दलहरी विहारासक्तं चेदृदयमिह किं तेन वपुषा वटुर्वागेहि वा यतिरति जटी वा तदितरो नरो वा यः कच्चिद्भवतु भव किं तेन भवति यदीयं मृत्पद्मं यदि भवदधीनां पशुपते त्वदीयस्त्वं सिंहो भवसि भवभारं च वहसि गुहायां गेहे वा बहिरपि वने भद्रिशिखरे जले वा वह्नो वा वसतु वसतेः किं वद फलं सदा ह्येऽस्मि वान्तःकरणमपि सिंहो तव पदे स्थितं चेद्योगोऽसौ
स च परमयोगी स च सुखी असारे संसारे निज भजन दूरे जड धिया भ्रमं तं मामन्धं परम कृपया पातु मुचितं मदन्यः को दीनस्तव कृपण रक्षाति निपुणः वदन्यः को वा मे त्रिजगति शरण्यः पशुपति प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपति प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वयैवाक्षन्तव्यः शिवमदपराधश्च सकलः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः उपेक्षा नो चेत् किं न हरसि भव ध्यानविमुखाम् दुरासा भूयिष्ठां विधिलिपि मसक्तो यदि भवान् शिरस्नाद्वैदात्रं न खलु सुवृत्तं पशुपति कथं वा निर्यत्यं करनकमुखे नैव लुलितं विरिञ्चि दीर्घायुर्भवतु भवत तत्परशिरः चतुष्कं संरक्ष्यं सकलु भुवि दैन्यं लिखितवान् विचारः को वा मां विशद कृपया पाति शिवति कटाक्षं व्यापारः स्वयमपि च दीनावनपरः फलद्वा पुण्यानां मयि करुणया वा त्वय विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलम् तदं प्रस्येयं मां स्थगयति नमः सम्भ्रमजुषाम् निलिम्पानां श्रेणीर्निजकनक माणिक्यमकुटः त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्वन्मूलं पुनरपि भजन्ति हरिमुखः कियद्वा दाक्षिण्यं तव शिवमदासा च कियति कदा वा मद्राक्षं वहसि करुणापूरितदृशा दुरासा भूयिष्ठे दुरिदीपगृह द्वारघटके दुरन्ति संसारे दुरितनिलये दुःखजनके मदायासं किं न व्यपनयसि कश्योपकृतये वदेयं प्रीतिश्चेत्तव शिव कृतार्थः खलु वयम् सदा मोहाटव्यं चरति युवतीनां कुचगिरो नटत्यासा कास्यटति झटिति स्वैर्यमकितः कपालिन्दिक्षो मे हृदय कपिमत्यन्त च फलम् दृढं भक्त्या बद्ध्वा शिव भवदधीनां कुरु विभो धृतिस्तम्भाधारं दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवस सन्मार्गघटितां स्मरारे मच्चेतस्फुटपटकुटिं प्राप्य द्विषदां जयस्वामिन् शक्या सह शिवगणैः सेवित विभो प्रलोभ्याध्यै रक्ताहरणपरतन्त्रोधनि गृहे प्रवेशोद्युक्तः सन्भ्रमति बहुधा तस्करपते इमं चेतश्चोरं कथमिह सहे शङ्कर विभो तवाधीनां कृत्वा मयि निरपराधे कुरु कृपां करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगता अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो तदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटपघटितमूर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः स्तवैर्ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केलिभिर्मदकलमहोक्षस्य ककुति स्थितं नीलग्रीवं त्रिनयनमुमाश्लिष्टवपुषं
कदा त्वां पश्येयं करधृतमृगं खण्डपरशुं कदा वा त्वां दृष्ट्वा गिरिश तव भव्याङ्घ्रियुगलं गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहं समाश्लिष्ट्याघ्राय स्फुटजलजगन्धान् परिमला अलभ्यां ब्रह्माद्यैर्मुदा मम भविष्यामि हृदये करस्ते हेमाद्रौ गिरिशनिकटस्थे दनपतौ गृहस्थे स्वपूजामरसुरभिचिन्तामणिगणे शिरस्ते शीतांशौ चरणयुगलस्थेऽखिलशुभे कमर्थं दास्येह्यं भवतु भवदर्थं मम मनः सारूप्यं तव पूजने शिव महादेवेति संकीर्तने सामीप्यं शिवभक्तिदुर्यजनता साङ्गत्य सम्भाषणे सालोक्यं सचराचरात्मक तनुध्याने भवानीपते सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहं त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहम् त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो दीक्षां मे दिश चाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थितां शम्भो लोकगुरो मदीय मनसः सौख्योपदेशं कुरु वस्त्रोद्धूतविदौ सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवहात्मतान्न पचने बर्हिर्मुखाध्यक्षता पात्रे कञ्चन गर्भतास्ति मयि चेत् बालेन्दुचूडामणे शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो ज्ञानं वा परमोपकारकमिदं त्वेकं पशूनां पते पश्यन् कुक्षिगतान् चराचरगणान् बाह्यस्थितान् रक्षितुं सर्वामर्त्यपलायनौषधमतिज्वालाकरं भीकरं निक्षिप्तं करलं गलेन गिलितं नोद्गीर्णमेव त्वया ज्वालोग्रस्य कलामरातिभयदः क्ष्वेलः कदं वा त्वया दृष्टः किं च करे धृतः करतले किं पक्वजम्बूफलम् जिह्वायां निहितश्च सिद्धकटिका पाकण्ठदेशे भृतः किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन् वद नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः पूजा वा स्मरण कदा श्रवणमप्यालोकनं मादृशां स्वामिन्नस्थिरदेवतानुसरणायासेन किं लभ्यते का वा मुक्तिरितः कुतु भवति चेत् किं प्रार्थनीयां तदा किं ब्रूमस्तव साहसं पशुपते कस्यास्ति सम्भोभवा धैर्यं चेदृशमात्मानः स्थितिरियं चानैकदं लभ्यते भ्रस्यद्देवगणं त्रसन्मुनिगणं नश्यत् प्रपञ्चं लयम् पश्यन्निर्भय एक एव विहरत्यानन्दसान्द्रो भवान् योगक्षेमधुरन्धरस्य सकलश्रेयप्रदोद्योगिनो दृष्ट्या दृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यान्वहम् भक्तो भक्तिगुणावृते मुदामृता पूर्णे प्रसन्ने मनः
वे साम्ब तवाग्रिपल्लवयुग संस्थाप्य संवित्फलम् सत्वं मन्त्रमुदीरयन् निज शरीरागारशुद्धिं वहान् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन् आम्नायाम्बुधिमादरणे सुमनः सङ्क समुद्यन्मनो मन्दानां दृढभक्तिरज्जुसहितं कृत्वा मतित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमताम् नित्यानन्दं सुधां निरन्तर रमा सौभाग्यमातन्वते प्राक्पुण्याचलमार्गदर्शित सुधामूर्तिः प्रसन्न शिवः सोमः सद्गणसेवितो मृगधरः पूर्णस्तमो मोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपादो निधिः प्रागल्भ्येन विजृम्भन्ते सुमनसां वृत्तिस्तदा जायते धर्मो मे चतुरङ्ग्रिकः सुचरितः पापं विनाशं गतम् कामक्रोधमदादयो विगलितः कालसुखाविष्कृतः ज्ञानानन्दमहौषधि सुफलित कैवल्यनाथे सदा मान्ये मानस पुण्डरीकनगरे राजावतंसे स्थिते तीयन्त्रेण वचोकटेन कविता कुल्योपकुल्याक्रमै रानीतैश्च सदाशिवस्य चरिताम्बोरासि दिव्यामृतै हृत्केदारयुताश्च भक्तिकलम स्नापल्यमातान्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेश भीति कुतः पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जया स्तोत्रध्याननतिप्रदक्षिण सपर्यालोकनाकर्णने जिह्वाचित्तशिरोङ्घ्रिहस्तनयनै श्रोत्रैरहं प्रार्थितो मामाज्ञापय तन्निरूपय मुहुर्मामेव च गाम्भीर्यं परिकापदं घनधृतिप्राकार उद्यद्गुणः तोमस्याप्तफलं घनेन्द्रियचयोद्वाराणि देहे स्थितः विद्यावस्तु समृद्धिरित्य किल सामग्रि समेते सदा दुर्गातिप्रियदेव मामक मनो दुर्गे निवासं कुरु मा गच्छस्त्वमितस्ततो गिरिशभो मय्येव वासं कुरु स्वामिन् आदिकिरात मामक मनः कान्तार सीमान्तरे वर्तन्ते बहुशो मृगामदजुषो मात्सर्यमोहादयः तान् हत्वा मृगया विनोदरुचित लाभं च सम्प्राप्स्यसि करलग्न मृगः करीन्द्रभङ्गो घनशार्दूल विकण्डनोस्तजन्तुः गिरिशो विषाद कृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतो वीहि छन्दस्साकिसिकान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः परैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्करपादपद्मयुगळी नीडे विहारं कुरु आकीर्णेन कराजिकान्ति विभवैरुद्यत्सुधा वैभवैः आधौ तेति पिच्छ पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छा विहारं कुरु स्थित्वा मानसराजहंस गिरिजा नादाङ्घ्रिसौधान्तरे शम्भुध्यान वसन्त संग्नि हृदा रामेघ जीर्णच्छदाः स्रस्त्रा भक्तिलताच्छटा विलसित पुण्यप्रवाळाश्रिताः दीप्यन्ते गुणकोरक जपवच पुष्पाच सद्वासनाः ज्ञानानन्द सुधामरन्दलहरि संवित्फला भुन्यतिः
నిత్యానందరసాలయం సురమునిస్వాతాంబుజాతాశ్రయం సద్విజసేవితం కలుషహృత్ తత్సాధ్వనావిష్కృతం శంభుధ్యాన సరోవరం వ్రజమనో హంసావతం సస్థిరం కిం క్షుద్రాశయ పల్వల భ్రమణ సంజాత సంప్రాప్స్యసి ఆనందామృత పూరిత హరపదాంబోజ బాలోద్యత స్థైరోపగ్నముపేత్య భక్తలతికా శాకోపశాకాన్విత ఉచ్చైర్మానస కాయమాన పటలి ఆక్రమ్య నిష్కల్మష నిత్యాభీష్ట ఫలప్రదా భవతు మే సత్కర్మ సంవర్ధిత సంధ్యారంభ విజృంభితం శృతిశిరస్థానాంతరాధిష్ఠితం సప్రేమ భ్రమరాభిరామ మసకృత్వద్వాసనాశోభితం భోగీంద్రాభరణం సమస్త సుమన పూజ్యం గుణావిష్కృతం సేవే శ్రీగిరి మల్లికార్జున మహాలింగం శివాలింగితం భృంగిచ్చానటనోత్కటక్కరిమదగ్రాహీ స్ఫురన్ మాధవ ఆహ్లాదో నాదయుతో మహాసితవపు పంచేశనాచాదృతః సర్వచ్చస్సు మనో వనేష సపునః సాక్షాన్మదీయే మనో రాజీవే భ్రమరాదిపో విహరతాం శ్రీశైలవాసీ విభుః కారుణ్యామృతవర్షిణం ఘన గ్రీష్మచ్చిదా కర్మఠం విద్యాసస్య బలోదయాయ సుమనః సంసేవ్యమిచ్ఛాకృతిం నృత్యద్భక్తిమయూరమద్రినిలయం చచ్చజ్జటామండలం శంభో వాంఛతి నీలకంఠర సదా త్వాం మే మనచ్ఛాతకః ఆకాశేన శిఖీ సమస్త పనినాం నేత్రాకలాపీనతాం అనుగ్రాహీ ప్రణవోపదేశ నినతై కేకీతి యోగీయతే శ్యామాం శైల సముద్రవాంగన రుచిం దృష్ట్వా నటంతం ముదా వేదాంతో పవనే విహార రసికం తం నీలకంఠం భజే సంధ్యాఘర్మదినాత్యయో హరికర ఘాత ప్రభూతానక ధ్వానో వారిత గర్జితం దివిశతాం దృష్టిచ్చఠా మండల భక్తానాం పరితోష బాష్ప వితతి పృష్టిం మయూరి శివ యస్మిన్ ముజ్వల తాండవం విజయతే తం నీలకంఠం భజే ఆధ్యాయామిత తేజసే శ్రుతిపదే వేద్యాయ సాధ్యాయతే విద్యానందమయాత్మనే త్రిజగత సంరక్షణోద్యోగినే ధ్యేయాయాఖిల యోగిభిః సురఘనే గేయాయ మాయావినే సమ్యక్ తాండవ సంభ్రమాయ జటినే సేయం నతిశంభవే నిత్యాయ త్రిగుణాత్మనే పురిజితే కాత్యాయని శ్రేయసే సత్యాయాది కుటుంబినే మునిమన ప్రత్యక్ష చిన్మూర్తయే మాయా సృష్టి జగత్రయాయ సకలాం నాయాంత సంచారిణే సాయం తాండవ సంభ్రమాయ జటినే సేయం నతిశంభవే నిత్యం సోదర పోషణాయ సకల నుద్దిశ్య విత్తాశయ వ్యక్తం పర్యటనం కరోమి భవత సేవాం న జానే విభో మజ్జన్మాంతర పుణ్యపాక బలతస్త్వం శర్వ సర్వాంతరః స్థిష్టస్యేవ హితేన వా పశుపతే రక్షణీయోస్మ్యహం ఏకో వారిజ బాంధవః క్షితినభో వ్యాప్తం తమో మండలం దిక్వాలోచన గోచరోపి భవతి త్వం కోటి సూర్యప్రభః వేద కిన్న భవస్య భోగనతరం పితృభవేన్మత్తమః తత్సర్వం వ్యపనీయ మే పశుపతే సాక్షాత్ ప్రసన్నో భవ హంసత్పద్మవనం సమిచ్చతి యదా నీలాంబుదం చాతకః కోకః కోకనత ప్రియం ప్రతిదినం చంద్రం చకోరస్తథా చేతో వాంఛతి మామకం పశుపతే చిన్మార్గమృగ్యం విభో గౌరీనాథ భవత్పదాబ్జయుగళం కైవల్య సౌఖ్యప్రదం
रोदस्तोयगुगश्रमेण पथिकच्छायान्तरो वृष्टितो पीतस्वस्तगृहं हस्तमति दिनप्रबुधान्वितम् दीपं सुप्तमसाकुलच्च शिखिनं शिखिताभृतस्त्वं तथा चेतः सर्वभयापहं व्रजसुखं शम्भो पदाम्भोरुहम् अङ्कोलं निजबीजसन्ततिरयस्कम् నిర్మల గారు మ్యూట్ ఆన్ చేసుకోండి. निजबीजसन्ततिरयस्कान्तोपलं सूचिका साध्वी नैज विभुं लताक्षितिरुगं सिन्धुः सरिद्वल्लभं प्राप्नोति गयता तथा पशुपतेः पादारविन्दद्वयं चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरुत्युच्यते आनन्दाश्रुभिरातनोति पुलकं नैर्मल्यतचादनं वाचा शङ्खमुखैस्थितैश्च जठरा पूर्तिं चरित्रामृतैः रुद्राक्षै बसितेन देववपुषो रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति मार्गावर्तितपादुका पशुपते रङ्गस्य कूर्चायते गण्डूषां निषेचनं पुररिपोर्दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकबलं नव्योपकारायते भक्ति किं न करोत्यहो वनचरो भक्तावतं सायते वक्षस्थाडनमन्तकस्य कठिनापस्मारसंवर्धनं भूभृत्पर्यटनं समुच्चरशिरः कोटीरसङ्घर्षणं कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विकरणं शम्भो सदाङ्गीकुरु वक्षस्थाडनशङ्कयावचलितो वैवस्वतो निर्जरागा कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निभृता श्लेषं भवानीपते यच्चेतास्तव पादपद्मभजनं तस्यैव किं दुर्लभम् क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडा मृगास्ते जनाः यत्कर्माचरितं मया च भवता प्रीत्यै भवत्येन तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निक्षितं तस्मा मामकरक्षणं पशुपते कर्तव्यमेव त्वया बहुविध परितोष बाष्पूरा स्फुटपुलकाङ्कित चारु भोगभूमिं चिरपदफलकाङ्क्षि सेव्यमानां परम सदाशिव भावनां प्रपद्ये अमितमुदमृतं मुहुर्दुहन्ति विमल भवत्पदगोष्ठमावसन्ति सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकाम् जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देवा अस्ति यदि राजमौले भवदाभरणस्य नास्मि किं पात्रम् अहरसि रगसि स्वतन्त्रबुद्ध्या वरिवसितुं सुलभ प्रसन्नमूर्तिः अगणितफलदायका प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति आरूढ भक्ति गुण कुंचित भाव चापयुक्तैः शिवस्मरण भान घाणैरमोघै निर्जित्य गिल्बिषर्भुञ्जीः सुधीन्द्रः आनन्दमावहति सुस्थिर राज्यलक्ष्मीं ज्ञानाञ्जनेन समावेक्ष्य तमः प्रदेशं पीत्वा महाबलिभीश्वर नाम मन्त्रैः दिव्याश्रितं भुजगभूषणमुद्वहन्ति ये पादपद्ममिह ते शिवते कृतार्थः भूधारतमुदावह दज्जपेक्षया श्रीबुधारये मतिमतः सुमते लभस्व केदारमाकलिता मुक्तिमहौषधीनां
पादारविन्दभजनं परमेश्वरस्य आशापाशक्लेशदुर्वसनादि वेदोदुग्धैर्दिव्यगन्धैरमन्दै आशाशाटिकस्य पादारविन्दं चेतः पेटिं वासितां मे तनोतु कल्याणीनं सरसचित्रगतिं सवेगं सर्वेङ्गितज्ञमनघं ध्रुवलक्षणाढ्याम् चेतः सुरङ्गमधिरुह्य चरास्मरारे नीतः समस्तजगतां वृषभाधिरूढः भक्तिर्महेश पदपुष्कर मा वसन्ति कादाम्बिनीव कुरुते परितोषवर्षं सम्पूरितो भवति यस्य मनस्तटाकः तज्जन्म सस्यमखिलं सफलं च नान्यात् बुद्धिः स्थिरभवितुमीश्वरपादपद्मा सक्तावधुर्विरहिणीव सदा स्मरन्ति सद्भावना स्मरण दर्शन कीर्तनादि सम्मोहितैव शिवमन्त्रजपेन विन्ते सदुपचार दिशानुबोधितां सविनयं सुहृदं तमुश्रितां मम समुद्धर बुद्धिमिमां प्रभो वरगुणेन नवोढवधुमिवा नित्यं योगी मनः सरोजदल संचार रक्षमत्तक्रमः शम्भो तेन कथं कठोर विमर्वाड्वक्षकवाटक्षतिः अत्यन्तं मृदुलं त्वदङ्घ्रियुगलम् आमे मनश्चिन्तयात् एतत् लोचनगोचरं कुरु विभो हस्तेन संवाहय एष चेष जनिं मनोस्य कठिनं तस्मिन्नटानीतिः मद्राक्षये गिरिसीम्नि कोमलपदन्यासः पुराभ्यासितः नो चेत् दिव्यगृहान्तर सुमनस्तल्पेषु वेद्यादिषु प्रायः स तु शिलातलेषु नटनं शम्भो किमर्थं तव कञ्चित्कमलमुमामहेश भवतपादारविन्दार्चनै कञ्चिज्ञानसमाधिविच्छन्नतिभिः कञ्चित् कदा कर्णनै कञ्चिदवीक्षणै नुतिभिः कञ्चित् दशामि तृषिं या प्राप्नोति मुदार्थदर्पितमना जीवान् समुक्ता खलु बाणत्वं वृषभत्वमर्थवपुषा भार्यात्वमार्यापते गोनित्वं सखिता मृदङ्गवहता चेत्यादिरूपं ततो त्वत्पादे नयनार्पणं च कृतवान् त्वद्देह भागो हरिः पूजात् पूजतरस्त एव हि न चेत् को वा त्वदन्योऽधिकः जननमृतियुतानां सेवया देवतानां न भवति सुकले संशयो नास्ति तत्र अजनिममृतरूपं साम्बमीशं भजन्ते या इह परमसौख्यं ते हि धन्या लभन्ते इव तव परिचर्या सन्निधानाय गौर्या भव मम गुणदुर्यां बुद्धिकन्यां प्रदास्ये सकलभवनबन्धो सच्चिदानन्दसिन्धो तदय हृदयकीः सर्वदा संवसत्वं चलति मदनदक्षो नैव पातालभेदी न च वनमृगयायं नैव लुप्तप्रवीणा अशनकुष्मभूसां वत्समुख्यां सपर्यां कथय कथय महन्ते कल्पयानीन्दुमौले पूजा द्रव्यसमृद्धयो विरचिता पूजं कथं कुर्महि पक्षित्वं न च वाकिटत्वमपि न प्राप्तं मया दुर्लभम् जाने मस्तकमङ्घ्रिपल्लवमुमा जाने न तेऽहं विभो न ज्ञानं हि पितामहेन हरिणा तत्त्वेन त्वद्रूपिणा अशनं गरलं पनीकलापो वसनं चर्म च वाहनं महोक्षः मम दासस्यसि किं किमस्ति शम्भो तव पदाम्बुजभक्तिमेव देहि यदा कृताम्बोनिधि सेतुबन्धनः करस्थलादः कृतपर्वतादिपः
भवानी ते लङ्घित पद्मसम्भवा तदा शिवार्चस्तव भावलक्ष्मः नतिभिर्नुतिभिस्त्वमीश पूजा विधिभिर्ध्यानसमाधिभिर्न तुष्टः धनुषा मुसलेन चाश्मभिर्वा वदते प्रीतिकरं तदा करोमि वचसा चरितं वदामि शम्भो रहमुद्योगविदासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदा शिवं नमामि आद्या विद्या हृद्गता निर्गतासि विद्या हृद्या हृद्गता त्वत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावे मुक्तिर्भाजनं राजमौले दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्य दुःख दुरहङ्कृति दुर्वचांसि सारं त्वदीय चरितं नितरां पिबन्तं गौरीश मामिह समुद्धर सत्कटाक्षैः सोमकलाधर मौलौ कोमलघनकन्धरे महामहसि स्वामिनि गिरिजानाते मामक हृदयं निरन्तरं रमताम् सारसनाते नयने तावेव करौ स एव कृतकृत्ययः ध्यायेयौ यो भर्गं वदति क्षेते सदा च तस्मरति अतिमृदुलौ मम चरणौ अतिकठिनं ते मनो भवानीशा इति विचिकित्सां संजजा शिवकथमासीत् गिरौ तथा प्रवेशः धैर्याङ्कुशेन निभृतं रभसादाकृष्य भक्तिशृङ्खलया पुरहर चरणालानि हृदयमदेभं वदान चिद्यन्तैः प्रचरत्यभितः प्रगल्भवृत्या मदवानीश मनः करिगरीयान् परिगृह्य नयेन भक्तिरज्वा परमस्तानुपदं दृढनयाम् सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उज्जुद्भूषा विशेषाम् उपगतविनयां द्योतमानार्थरेखाम् कल्याणीं देवगौरी प्रिय मम कविता कन्यकां त्वं गृहाणा इदं ते युक्तं वा परमशिवकारुण्यजलधे गतौ तिर्यग्रूपं तव पदशिरोदर्शनधिया हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ शमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः स्तोत्रेणालमहं प्रवस्मिन् मृषा देवा विरिञ्चादयः स्तोत्यानां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः माहात्म्यग्रविचारण प्रकरणे दानास्तुषस्तोमवत् दूतास्त्वां विदुरोत्तमफलं शम्भो भवसेवकाः। श्रीमदादि शंकराचार्य विरचित शिवानंद लहरी स्तोत्र सहितं संपूर्णम्।